ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम्। वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव। त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम्। येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम्। सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे। पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम्। तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे। भोक्तुं व्रतश्च स नृपेण परार्थिशीलः मन्दं जगाम यमुनां नियमान् विधास्यन्। राज्ञाथ पारणमुहूर्तसमाप्तिखेदा द्वारैव पारणमकारि भवत्परेण। प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृत जटो कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाञ्च कंपे। त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावीत्। धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम्। कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वं ययौ स च भवन्तमवन्दतैव। भूयो भवन्निलयमेत्य मुनिं नमन्तं प्रोचे भवानहमृषेणनुभक्तदासः। ज्ञानं तपश्च विनयान्वितमेव मान्यं यः ब्रह्मरीशपदमेव भजेति भूमन्। तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत्। चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन्। राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं। भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत्। सायुज्यमाप च स मां पवनेशपायाः। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।